अर्थातो दिनचर्याध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। ब्राह्मे मुहूर्त उत्तिष्ठेत् ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः ब्राह्मे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तां निर्वर्त्य कृतशौचविधिस्ततः अर्कन्यग्रोधखदिर करञ्जककुभादिजं प्रातर्भुक्त्वा च मृद्वग्रं कषायकटुतिक्तकम् अर्कन्यग्रोधखदिरकरञ्जककुभादिजं प्रातर्भुक्त्वा च मृद्वग्रं कषायकटुतिक्तकम् अर्कन्यग्रोधखदिरकरञ्जककुभादिजं प्रातर्भुक्त्वा च मृद्वग्रं कषायकटुतिक्तकम् अर्कन्यग्रोधखदिरकरञ्जककुभादिजं प्रातर्भुक्त्वा च मृद्वग्रं कषायकटुतिक्तकम् कनीन्यग्रसमस्थौल्यं प्रगुणं द्वादशाङ्गुलं भक्षयेद्दन्तपवनं दन्तमांसान्यबाधयन् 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 नाद्यादजीर्णवमथु श्वासकासज्वरार्दिति तृष्णास्य पाकहृन्नेत्र शिरः कर्णामयी च तत् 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 सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत् चक्षुस्तेजोमयं तस्य विशेषात् श्लेष्मतो भयम् सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत्
चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम् चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम् सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत् चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम् सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत् चक्षुस्तेजोमयं तस्य विशेषाश्लेष्मतो भयम् योजयेत् सप्तरात्रेऽस्मात् श्रावणार्थं रसाञ्जनम् ततो नावनगण्डूष धूमताम्बूलभाग् भवेत् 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 ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषां विषमूर्च्छामदार्तानाम् अपथ्यं शोषिणामपि ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषां विषमूर्च्छामदार्तानामपथ्यं शोषिणामपि ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषां विषमूर्च्छामदार्तानामपथ्यं शोषिणामपि ताम्बूलं क्षतपित्तास्र रूक्षोत्कुपितचक्षुषां विषमूर्च्छामदार्तानामपथ्यं शोषिणामपि अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदार्ढ्यकृत अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदार्ढ्यकृत अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदार्ढ्यकृत अभ्यङ्गमाचरेन्नित्यं सजराश्रमवातः दृष्टिप्रसादपुष्ट्यायुः स्वप्नसुत्वक्त्वदार्ढ्यकृत शिरश्रवणपादेषु तं विशेषेण शीलयेत् वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः शिरश्रवणपादेषु तं विशेषेण शीलयेत् वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः शिरश्रवणपादेषु तं विशेषेण शीलयेत् वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः शिरश्रवणपादेषु तं विशेषेण शीलयेत् वर्ज्योऽभ्यङ्गः कफग्रस्त कृतसंशुद्ध्यजीर्णिभिः
लाघवं कर्म सामर्थ्यं लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः दीप्तोऽग्निर्मेधसः क्षयः विभक्तघनगात्रत्वं विभक्तघनगात्रत्वं व्यायामादुपजायते व्यायामादुपजायते लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः विभक्तघनगात्रत्वं व्यायामादुपजायते विभक्तघनगात्रत्वं व्यायामादुपजायते लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः विभक्तघनगात्रत्वं व्यायामादुपजायते लाघवं कर्म सामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः विभक्तघनगात्रत्वं व्यायामादुपजायते वातपित्तामयी बालः वातपित्तामयी बालः वृद्धो जीर्णी च तं त्यजेत् वृद्धो जीर्णी च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः बलिभिः स्निग्धभोजिभिः वातपित्तामयी बालो वृद्धो जीर्णी च तं त्यजेत् वातपित्तामयी बालो वृद्धो जीर्णी च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः वातपित्तामयी बालो वृद्धो जीर्णी च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः वातपित्तामयी बालो वृद्धो जीर्णी च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु बलिभिः स्निग्धभोजिभिः शीतकाले वसन्ते च शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः मर्दयेच्च समन्ततः शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः तृष्णाक्षयः प्रथमकः तृष्णाक्षयः प्रथमकः रक्तपित्तं श्रमः क्लमः रक्तपित्तं श्रमः क्लमः अतिव्यायामतः कासः अतिव्यायामतः कासः ज्वरश्छर्दिश्च जायते ज्वरश्छर्दिश्च जायते तृष्णाक्षयः प्रथमको रक्तपित्तं श्रमः क्लमः तृष्णाक्षयः प्रथमको रक्तपित्तं श्रमः क्लमः अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते तृष्णाक्षयः प्रथमको रक्तपित्तं श्रमः क्लमः अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते तृष्णाक्षयः प्रथमको रक्तपित्तं श्रमः क्लमः अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते व्यायामजागराध्वस्त्री व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसं हास्यभाष्यादिसाहसं गजं सिंह इवाकर्षन् गजं सिंह इवाकर्षन् भजन्नतिविनश्यति भजन्नतिविनश्यति व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसं व्यायामजागराध्वस्त्री हास्यभाष्यादिसाहसं
गजं सिंह इवाकर्षन् भजन्नति विनश्यति गजं सिंह इवाकर्षन् भजन्नति विनश्यति व्यायामजागराध्वस्त्रीहास्यभाष्यादिसाहसं गजं सिंह इवाकर्षन् भजन्नति विनश्यति व्यायामजागराध्वस्त्रीहास्यभाष्यादिसाहसं गजं सिंह इवाकर्षन् भजन्नति विनश्यति उद्वर्तनं कफहरम् उद्वर्तनं कफहरं मेधसः प्रविलायनम् मेधसः प्रविलायनं स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् त्वक्प्रसादकरं परम् उद्वर्तनं कफहरं मेधसः प्रविलायनम् उद्वर्तनं कफहरं मेधसः प्रविलायनम् स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् उद्वर्तनं कफहरं मेधसः प्रविलायनम् स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् उद्वर्तनं कफहरं मेधसः प्रविलायनं स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् दीपनं वृष्यमायुष्यं दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् स्नानमूर्जाबलप्रदम् कण्डूमलश्रमस्वेद कण्डूमलश्रमस्वेद तन्द्रात्रिड्डाहपाप्मजित् तन्द्रात्रिड्डाहपाप्मजित् दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् कण्डूमलश्रमस्वेद तन्द्रात्रिड्डाहपाप्मजित् कण्डूमलश्रमस्वेद तन्द्रात्रिड्डाहपाप्मजित् दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् कण्डूमलश्रमस्वेद तन्द्रात्रिड्डाहपाप्मजित् दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् कण्डूमलश्रमस्वेद तन्द्रात्रिड्डाहपाप्मजित् उष्णाम्बुनाधः कायस्य उष्णाम्बुनाधः कायस्य परिषेको बलावहः परिषेको बलावहः तेनैव तूत्तमाङ्गस्य तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् बलहृत्केशचक्षुषाम् उष्णाम्बुनाधः कायस्य परिषेको बलावहः उष्णाम्बुनाधः कायस्य परिषेको बलावहः तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् उष्णाम्बुनाधः कायस्य परिषेको बलावहः तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् उष्णाम्बुनाधः कायस्य परिषेको बलावहः तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् स्नानमर्दितनेत्रास्य स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु कर्णरोगातिसारिषु आध्मानपीनसाजीर्ण आध्मानपीनसाजीर्ण भुक्तवत्सु च गर्हितम् भुक्तवत्सु च गर्हितम् स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु आध्मानपीनसाजीर्ण भुक्तवत्सु च गर्हितम् आध्मानपीनसाजीर्ण भुक्तवत्सु च गर्हितम् स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु आध्मानपीनसाजीर्ण भुक्तवत्सु च गर्हितम् स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु आध्मानपीनसाजीर्ण भुक्तवत्सु च गर्हितम् जीर्णे हितं मितं चाद्यात् जीर्णे हितं मितं चाद्यात् न वेगानीरयेद्बलात् न वेगानीरयेद्बलात्
न वेगितोऽन्यकार्यस्यात् न वेगितोऽन्यकार्यस्यात् नाजित्वा साध्यमामयम् नाजित्वा साध्यमामयम् जीर्णे हितं मितं चाद्यान्न वेगानीरयेद्बलात् जीर्णे हितं मितं चाद्यान्न वेगानीरयेद्बलात् न वेगितोऽन्यकार्यस्यान्नाजित्वा साध्यमामयम् न वेगितोऽन्यकार्यस्यान्नाजित्वा साध्यमामयम् जीर्णे हितं मितं चाद्यान्न वेगानीरयेद्बलात् न वेगितोऽन्यकार्यस्यान्नाजित्वा साध्यमामयम् जीर्णे हितं मितं चाद्यान्न वेगानीरयेद्बलात् न वेगितोऽन्यकार्यस्यान्नाजित्वा साध्यमामयम् सुखार्थाः सर्वभूतानां सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः मताः सर्वाः प्रवृत्तयः सुखं च न विना धर्मात् सुखं च न विना धर्मात् तस्माद्धर्मपरो भवेत् तस्माद्धर्मपरो भवेत् सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखं च न विना धर्मात् तस्माद्धर्मपरो भवेत् सुखं च न विना धर्मात् तस्माद्धर्मपरो भवेत् सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखं च न विना धर्मात् तस्माद्धर्मपरो भवेत् सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखं च न विना धर्मात् तस्माद्धर्मपरो भवेत् भक्त्या कल्याणमित्राणि भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः सेवेतेतरदूरगः हिंसास्तेयान्यथा कामम् हिंसास्तेयान्यथा कामम् पैशुन्यं परुषान्वृते वैशुन्यं परुषान्वृते भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः हिंसास्तेयान्यथा कामं पैशुन्यं परुषान्वृते हिंसास्तेयान्यथा कामम् पैशुन्यं परुषान्वृते भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः हिंसास्तेयान्यथा कामं पैशुन्यं परुषान्वृते भक्त्या कल्याणमित्राणि सेवेतेतरदूरगः हिंसास्तेयान्यथा कामम् पैशुन्यं परुषान्वृते संभिन्नालापं व्यापादम् संभिन्नालापं व्यापादम् अभिध्यां दृग्विपर्ययम् अभिध्यां दृग्विपर्ययम् पापं कर्मेति दशधा पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत् कायवाङ्मानसैस्त्यजेत् संभिन्नालापं व्यापादमभिध्यां दृग्विपर्ययम् संभिन्नालापं व्यापादमभिध्यां दृग्विपर्ययम् पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत् पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत् संभिन्नालापं व्यापादमभिध्यां दृग्विपर्ययम् पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत् संभिन्नालापं व्यापादमभिध्यां दृग्विपर्ययम् पापं कर्मेति दशधा कायवाङ्मानसैस्त्यजेत् अवृत्तिव्याधिशोकार्तान् अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः अनुवर्तेत शक्तितः आत्मवत् सततं पश्येत् आत्मवत् सततं पश्येत् अपि कीटपिपीलिकम् अपि कीटपिपीलिकम् अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः अवृत्तिव्याधिशोकार्तान् अनुवर्तेत शक्तितः आत्मवत् सततं पश्येदपि
प्रवृत्तिव्याधिशोकार्ताननुवर्तेत शक्तितः आत्मवत् सततं पश्येदपि कीटपिपीलिकम् अर्चयेद्देवगो विप्र अर्चयेद्देवगो विप्र वृद्धवैद्यनृपातिथीन् वृद्धवैद्यनृपातिथीन् विमुखान्नार्थिनः कुर्यात् विमुखान्नार्थिनः कुर्यात् नावमन्येत नाक्षिपेत् नावमन्येत नाक्षिपेत् अर्चयेद्देवगो विप्रवृद्धवैद्यनृपातिथीन् अर्चयेद्देवगो विप्रवृद्धवैद्यनृपातिथीन् विमुखान्नार्थिनः कुर्यान्नावमन्येत नाक्षिपेत् विमुखान्नार्थिनः कुर्यान्नावमन्येत नाक्षिपेत् अर्चयेद्देवगो विप्रवृद्धवैद्यनृपातिथीन् विमुखान्नार्थिनः कुर्यान्नावमन्येत नाक्षिपेत् अर्चयेद्देवगो विप्रवृद्धवैद्यनृपातिथीन् विमुखान्नार्थिनः कुर्यान्नावमन्येत नाक्षिपेत् उपकारप्रधानः स्यात् उपकारप्रधानः स्यात् अपकारपरेऽप्यरौ अपकारपरेऽप्यरौ सम्पद्विपत्स्वेकमनाः सम्पद्विपत्स्वेकमनाः हेतावीर्षेत्फलेन तु हेतावीर्षेत्फलेन तु उपकारप्रधानः स्यादपकारपरेऽप्यरौ उपकारप्रधानः स्यादपकारपरेऽप्यरौ सम्पद्विपत्स्वेकमना हेतावीर्षेत्फलेन तु सम्पद्विपत्स्वेकमना हेतावीर्षेत्फलेन तु उपकारप्रधानः स्यादपकारपरेऽप्यरौ सम्पद्विपत्स्वेकमना हेतावीर्षेत्फलेन तु उपकारप्रधानः स्यादपकारपरेऽप्यरौ सम्पद्विपत्स्वेकमना हेतावीर्षेत्फलेन तु काले हितं मितं ब्रूयात् काले हितं मितं ब्रूयात् अविसंवादिपेशलम् अविसंवादिपेशलम् काले हितं मितं ब्रूयादविसंवादिपेशलम् काले हितं मितं ब्रूयादविसंवादिपेशलम् पूर्वाभिभाषी सुमुखः पूर्वाभिभाषी सुमुखः सुशीलः करुणां मृदुः सुशीलः करुणां मृदुः नैकः सुखी न सर्वत्र नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः विश्रब्धो न च शङ्कितः पूर्वाभिभाषी सुमुखः सुशीलः करुणां मृदुः पूर्वाभिभाषी सुमुखः सुशीलः करुणां मृदुः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः पूर्वाभिभाषी सुमुखः सुशीलः करुणां मृदुः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः पूर्वाभिभाषी सुमुखः सुशीलः करुणां मृदुः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः न कञ्चिदात्मनः शत्रुं न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुं नात्मानं कस्यचिद्रिपुं प्रकाशयेन्नापमानं प्रकाशयेन्नापमानं न च निःस्नेहतां प्रभोः न च निःस्नेहतां प्रभोः न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुं न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुं प्रकाशयेन्नापमानं न च निःस्नेहतां प्रभोः प्रकाशयेन्नापमानं न च निःस्नेहतां प्रभोः न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुं प्रकाशयेन्नापमानं न च निःस्नेहतां प्रभोः न कञ्चिदात्मनः शत्रुं नात्मानं कस्यचिद्रिपुं प्रकाशयेन्नापमानं न च निःस्नेहतां प्रभोः जनस्याशयमालक्ष्य जनस्याशयमालक्ष्य
यो यथा परितुष्यति यो यथा परितुष्यति तं तथैवानुवर्तेत तं तथैवानुवर्तेत पराराधनपण्डितः पराराधनपण्डितः जनस्याशयमालक्ष्य यो यथा परितुष्यति जनस्याशयमालक्ष्य यो यथा परितुष्यति तं तथैवानुवर्तेत पराराधनपण्डितः तं तथैवानुवर्तेत पराराधनपण्डितः जनस्याशयमालक्ष्य यो यथा परितुष्यति तं तथैवानुवर्तेत पराराधनपण्डितः जनस्याशयमालक्ष्य यो यथा परितुष्यति तं तथैवानुवर्तेत पराराधनपण्डितः न पीडयेदिन्द्रियाणि न पीडयेदिन्द्रियाणि न चैतान्यतिलालयेत् न चैतान्यतिलालयेत् न पीडयेदिन्द्रियाणि न चैतान्यतिलालयेत् न पीडयेदिन्द्रियाणि न चैतान्यतिलालयेत् त्रिवर्गशून्यं नारम्भम् त्रिवर्गशून्यं नारम्भम् भजेत्तं चाविरोधयन् भजेत्तं चाविरोधयन् अनुयायात् प्रतिपदम् अनुयायात् प्रतिपदम् सर्वधर्मेषु मध्यमाम् सर्वधर्मेषु मध्यमाम् त्रिवर्गशून्यं नारम्भं भजेत्तं चाविरोधयन् त्रिवर्गशून्यं नारम्भं भजेत्तं चाविरोधयन् अनुयायात् प्रतिपदं सर्वधर्मेषु मध्यमाम् अनुयायात् प्रतिपदं सर्वधर्मेषु मध्यमाम् त्रिवर्गशून्यं नारम्भं भजेत्तं चाविरोधयन् अनुयायात् प्रतिपदं सर्वधर्मेषु मध्यमाम् त्रिवर्गशून्यं नारम्भं भजेत्तं चाविरोधयन् अनुयायात् प्रतिपदं सर्वधर्मेषु मध्यमाम् नीचरोमनखश्मश्रुः नीचरोमनखश्मश्रुः निर्मलाङ्घ्रिमलायनः निर्मलाङ्घ्रिमलायनः स्नानशीलस्तु सुरभिः स्नानशीलस्तु सुरभिः सुवेशोऽनुल्बणोज्ज्वलः सुवेशोऽनुल्बणोज्ज्वलः नीचरोमनखश्मश्रुर्निर्मलाङ्घ्रिमलायनः नीचरोमनखश्मश्रुर्निर्मलाङ्घ्रिमलायनः स्नानशीलस्तु सुरभिः सुवेशोऽनुल्बणोज्ज्वलः स्नानशीलस्तु सुरभिः सुवेशोऽनुल्बणोज्ज्वलः नीचरोमनखश्मश्रुर्निर्मलाङ्घ्रिमलायनः स्नानशीलस्तु सुरभिः सुवेशोऽनुल्बणोज्ज्वलः नीचरोमनखश्मश्रुर्निर्मलाङ्घ्रिमलायनः स्नानशीलस्तु सुरभिः सुवेशोऽनुल्बणोज्ज्वलः धारयेत् सततं रत्न धारयेत् सततं रत्न सिद्धमन्त्रमहौषधीः सिद्धमन्त्रमहौषधीः सातपत्रपदत्राणः सातपत्रपदत्राणः विचरेद्युगमात्रदृक् विचरेद्युगमात्रदृक् धारयेत् सततं रत्नसिद्धमन्त्रमहौषधीः धारयेत् सततं रत्नसिद्धमन्त्रमहौषधीः सातपत्रपदत्राणो विचरेद्युगमात्रदृक् सातपत्रपदत्राणो विचरेद्युगमात्रदृक् धारयेत् सततं रत्नसिद्धमन्त्रमहौषधीः सातपत्रपदत्राणो विचरेद्युगमात्रदृक् धारयेत् सततं रत्नसिद्धमन्त्रमहौषधीः सातपत्रपदत्राणो विचरेद्युगमात्रदृक् निशिचात्यैके कार्ये निशिचात्यैके कार्ये दण्डीमौलिसहायवान् दण्डीमौलिसहायवान् चैत्यपूज्यध्वजाशस्तक् चैत्यपूज्यध्वजाशस्त छायाभस्मतुषाशुचीन् छायाभस्मतुषाशुचीन् निशिचात्यैके कार्ये दण्डीमौलिसहायवान्
निशिचात्यैके कार्ये दण्डी मौली सहायवान् चैत्यपूज्यध्वजाशस्तच्छाया भस्मतुषा शुचीन् चैत्यपूज्यध्वजाशस्तच्छाया भस्मतुषा शुचीन् निशिचात्यैके कार्ये दण्डी मौली सहायवान् चैत्यपूज्यध्वजाशस्तच्छाया भस्मतुषा शुचीन् निशिचात्यैके कार्ये दण्डी मौली सहायवान् चैत्यपूज्यध्वजाशस्तच्छाया भस्मतुषा शुचीन् नाक्रामेच्छर्करालोष्ट बलिस्नानभुवो न च बलिस्नानभुवो न च नदीं तरेन्न बाहुभ्याम् नाग्निस्कन्धमभिव्रजेत् नाक्रामेच्छर्करालोष्टबलिस्नानभुवो न च नाक्रामेच्छर्करालोष्टबलिस्नानभुवो न च नदीं तरेन्न बाहुभ्याम् नाग्निस्कन्धमभिव्रजेत् नदीं तरेन्न बाहुभ्याम् नाग्निस्कन्धमभिव्रजेत् नाक्रामेच्छर्करालोष्टबलिस्नानभुवो न च नदीं तरेन्न बाहुभ्याम् नाग्निस्कन्धमभिव्रजेत् नाक्रामेच्छर्करालोष्टबलिस्नानभुवो न च नदीं तरेन्न बाहुभ्याम् नाग्निस्कन्धमभिव्रजेत् सन्दिग्धनावं वृक्षं च सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टया नवतत् नारोहेद्दुष्टया नवतत् नासंवृतमुखः कुर्यात् नासंवृतमुखः कुर्यात् श्रुतिहास्यविजृम्भणम् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टया नवत् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टया नवत् नासंवृतमुखः कुर्यात् श्रुतिहास्यविजृम्भणम् नासंवृतमुखः कुर्यात् श्रुतिहास्यविजृम्भणम् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टया नवतत् नासंवृतमुखः कुर्यात् श्रुतिहास्यविजृम्भणम् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टया नवतत् नासंवृतमुखः कुर्यात् श्रुतिहास्यविजृम्भणम् नासिकां न विकुष्णीयात् नाकस्माद्विलिखेद्भुवम् नाङ्गैश्चेष्टेत विगुणम् नासीतोत्कटकश्चिरम् नासिकां न विकुष्णीयान्नाकस्माद्विलिखेद्भुवम् नासिकां न विकुष्णीयान्नाकस्माद्विलिखेद्भुवम् नाङ्गैश्चेष्टेत विगुणम् नासीतोत्कटकश्चिरम् नाङ्गैश्चेष्टेत विगुणम् नासीतोत्कटकश्चिरम् नासिकां न विकुष्णीयान्नाकस्माद्विलिखेद्भुवम् नाङ्गैश्चेष्टेत विगुणम् नासीतोत्कटकश्चिरम् नासिकां न विकुष्णीयान्नाकस्माद्विलिखेद्भुवम् नाङ्गैश्चेष्टेत विगुणम् नासीतोत्कटकश्चिरम् देहवाक्चेतसां चेष्टाः प्राक्श्रमाद्विनिवर्तयेत् नोर्ध्वजानुश्चिरं तिष्ठेत् नक्तं सेवेत नद्रुमम् देहवाक्चेतसां चेष्टाः प्राक्श्रमाद्विनिवर्तयेत् नोर्ध्वजानुश्चिरं तिष्ठेन्नक्तं सेवेत नद्रुमम् देहवाक्चेतसां चेष्टाः प्राक्श्रमाद्विनिवर्तयेत् नोर्ध्वजानुश्चिरं तिष्ठेन्नक्तं सेवेत नद्रुमम् देहवाक्चेतसां चेष्टाः प्राक्श्रमाद्विनिवर्तयेत्
नोर्ध्वजानुश्चिरं तिष्ठेन्नक्तं सेवेत न द्रुमम् तथा चत्वरचैत्यान्तः चतुष्पथसुरालयान् सूनाटवीशून्यग्रह श्मशानानि दिवापि न तथा चत्वरचैत्यान्तश्चतुष्पथसुरालयान् सूनाटवीशून्यगृह श्मशानानि दिवापि न तथा चत्वरचैत्यान्तश्चतुष्पथसुरालयान् सूनाटवीशून्यगृह श्मशानानि दिवापि न तथा चत्वरचैत्यान्तश्चतुष्पथसुरालयान् सूनाटवीशून्यगृह श्मशानानि दिवापि न सर्वथेक्षेतनादित्यम् न भारं शिरसा वहेत् नेक्षेत प्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च सर्वथेक्षेतनादित्यं न भारं शिरसा वहेत् नेक्षेत प्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च सर्वथेक्षेतनादित्यं न भारं शिरसा वहेत् नेक्षेत प्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च सर्वथेक्षेतनादित्यं न भारं शिरसा वहेत् नेक्षेत प्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च मद्यविक्रयसन्धान दानानि नाचरेत् मद्यविक्रयसन्धान दानानि नाचरेत् पुरोवातातपरजः तुषारपरुषानिलान् अनृजुहुक्षवथूद्गार कासस्वप्नान्नमैथुनम् पुरोवातातपरजस्तुषारपरुषानिलान् अनृजुहुक्षवथूद्गार कासस्वप्नान्नमैथुनम् पुरोवातातपरजस्तुषारपरुषानिलान् अनृजुहुक्षवथूद्गार कासस्वप्नान्नमैथुनम् पुरोवातातपरजस्तुषारपरुषानिलान् अनृजुहुक्षवथूद्गार कासस्वप्नान्नमैथुनम् कूलछायां नृपद्विष्टं व्यालदंष्ट्रिविषाणिनः हीनानार्याति निपुण सेवां विग्रहमुत्तमैः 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 सन्ध्यास्वभ्यवहारस्त्री स्वप्नाध्ययनचिन्तनम्
शत्रुसत्रगणाकीर्ण शत्रुसत्रगणाकीर्ण गणिकापणिकाशनम् गणिकापणिकाशनम् सन्ध्यास्वभ्यवहारस्त्रीस्वप्नाध्ययनचिन्तनम् सन्ध्यास्वभ्यवहारस्त्रीस्वप्नाध्ययनचिन्तनम् शत्रुसत्रगणाकीर्ण गणिकापणिकाशनम् शत्रुसत्रगणाकीर्ण गणिकापणिकाशनम् सन्ध्यास्वभ्यवहारस्त्रीस्वप्नाध्ययनचिन्तनम् शत्रुसत्रगणाकीर्ण गणिकापणिकाशनम् सन्ध्यास्वभ्यवहारस्त्रीस्वप्नाध्ययनचिन्तनम् शत्रुसत्रगणाकीर्ण गणिकापणिकाशनम् गात्रवक्त्रनखैर्वाद्यम् गात्रवक्त्रनखैर्वाद्यम् हस्तकेशावधूननम् हस्तकेशावधूननम् तोयाग्निपूज्यमध्येन तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् यानं धूमं शवाश्रयम् गात्रवक्त्रनखैर्वाद्यम् हस्तकेशावधूननम् गात्रवक्त्रनखैर्वाद्यम् हस्तकेशावधूननम् तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् गात्रवक्त्रनखैर्वाद्यम् हस्तकेशावधूननम् तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् गात्रवक्त्रनखैर्वाद्यम् हस्तकेशावधूननम् तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् मद्यातिशक्तिं विश्रम्भ मद्यातिशक्तिं विश्रम्भ स्वातन्त्र्ये स्त्रीषु च त्यजेत् स्वातन्त्र्ये स्त्रीषु च त्यजेत् मद्यातिशक्तिं विश्रम्भ स्वातन्त्र्ये स्त्रीषु च त्यजेत् मद्यातिशक्तिं विश्रम्भ स्वातन्त्र्ये स्त्रीषु च त्यजेत् आचार्यः सर्वचेष्टासु आचार्यः सर्वचेष्टासु लोक एव हि धीमतः लोक एव हि धीमतः अनुकुर्यात्तमेवातः अनुकुर्यात्तमेवातः लौकिकेऽर्थे परीक्षकः लौकिकेऽर्थे परीक्षकः आचार्यः सर्वचेष्टासु लोक एव हि धीमतः आचार्यः सर्वचेष्टासु लोक एव हि धीमतः अनुकुर्यात्तमेवातो लौकिकेऽर्थे परीक्षकः अनुकुर्यात्तमेवातो लौकिकेऽर्थे परीक्षकः आचार्यः सर्वचेष्टासु लोक एव हि धीमतः अनुकुर्यात्तमेवातो लौकिकेऽर्थे परीक्षकः आचार्यः सर्वचेष्टासु लोक एव हि धीमतः अनुकुर्यात्तमेवातो लौकिकेऽर्थे परीक्षकः आर्द्रसन्तानतात्यागः आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः कायवाक्चेतसां दमः स्वार्थबुद्धिः परार्थेषु स्वार्थबुद्धिः परार्थेषु पर्याप्तमिति सद्व्रतम् पर्याप्तमिति सद्व्रतम् आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः स्वार्थबुद्धिः परार्थेषु पर्याप्तमिति सद्व्रतम् स्वार्थबुद्धिः परार्थेषु पर्याप्तमिति सद्व्रतम् आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः स्वार्थबुद्धिः परार्थेषु पर्याप्तमिति सद्व्रतम् आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः स्वार्थबुद्धिः परार्थेषु पर्याप्तमिति सद्व्रतम् नक्तं दिनानि मे यान्ति नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति कथं भूतस्य सम्प्रति दुःखभाङ् न भवत्येवम् दुःखभाङ् न भवत्येवम् नित्यं सन्निहितस्मृतिः नित्यं सन्निहितस्मृतिः
नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति दुःखभाङ् न भवत्येवं नित्यं सन्निहितस्मृतिः दुःखभाङ् न भवत्येवं नित्यं सन्निहितस्मृतिः नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति दुःखभाङ् न भवत्येवं नित्यं सन्निहितस्मृतिः नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति दुःखभाङ् न भवत्येवं नित्यं सन्निहितस्मृतिः इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यम् यशो लोकांश्च शाश्वतान् इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यं यशो लोकांश्च शाश्वतान् इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यं यशो लोकांश्च शाश्वतान् इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यं यशो लोकांश्च शाश्वतान् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दिनचर्या नाम 2.